अमृतं हिनाय भवति नान्यपन्था अहिनाय विद्यते सहस्रशीर्षं देवं विश्वाक्षं विश्वशम्भुवं विश्वं नारायणदेवम् अक्षरं परमं पदं विश्वत्परमां नित्यं विश्वं नारायणफलं विस्मयमेवेदं पुरुषस्त्वजितिमुपजीवति पतिं विस्मरस्येरगं शाश्वतं शिवमुच्युतं नारायणमाध्येयं विश्वात्मानं परायणं नारायण परो ज्योतिरात्मा नारायण परः नारायण परब्रह्मतत्त्वं नारायण परः नारायण परो ज्ञानादानं नारायण परः यत्र किञ्चित् जगत्सर्यं दृश्यते श्रूयतेऽपि वा आतस्तभूतत्वं व्याप्तं नारायणस्थितः अनन्तमव्यगविगं मधुद्रेकं विश्वसम्भवं पद्मकोशप्रसीकास्यां हृदयास्थातुमुखम् अधोनिष्ठा विश्वस्यान्ते नाभ्या उपरितिष्ठति जालबुलाकनं भान्ति विश्वत्सा यद्ब्रह्मा शतङ्गशिलाभस्तुं मद्योतो सन्निधं तस्यन्ते सुदृढं सूत्रं तस्मिस्तेदं प्रतिष्ठितं तस्य मध्ये महानग्निरविच्छादमुखः स्वगुरुपद्भिर्जन्मिष्ठं नारायणमधुकविः स्वर्गुरुपद्भिर्महिष्ठायि रश्मिन्या सञ्चितन्तदा सप्ताहस्त्रैश्चित्रं देवं आपादनमस्तकः तस्य मध्ये वंशीका नियोग्य व्यवस्थितः नीलयो यदि मध्यस्थार्थे किल्लिकेति भास्करः नीवारसुवर्धन्यै पीतभास्करतनुपमः तस्यास्तिकायां मध्ये परमात्मा व्यवस्थितः सब्रह्मस्तस्यवस्य हरि सस्यसिद्धरुत्परमस्वरात् योपां पुष्पं वेद पुष्पवान् चन्द्रमान् पशुमान् भवति चन्द्रमा हवा पुष्पं पुष्पवान् पशुमान् भवति एवं वेद योपामायतनं वेद आयतनवान् भवति अग्निर्वा अपामायतनम् आयतनवान् भवति योरग्नेरायतनं वेद आयतनवान् भवति आपो वैरग्नोरायतनम् आयतनवान् भवति य एवं वेद योपामायतनं वेद आयतनवान् भवति वायु वा अपामायतनम् आयतनवान् भवति यो वायोरायतनं वेद आयतनवान् भवति आपो वै वायोरायतनम् आयतनवान् भवति य एवं वेद योपामायतनं वेद आयतनवान् भवति आपो वै तपन्नपायतनम् आयतनवान् भवति यो मुक्षतः आयतनं वेद आयतनवान् भवति आपो वै आमुक्षतः आयतनम् आयतनवान् भवति य एवं वेद योपामायतनं वेद आयतनवान् भवति चन्द्रमा पामायतनम् आयतनवान् भवति यश्चन्द्रमस आयतनं वेद आयतनवान् भवति आपो वै